आदौ हैरण्यगर्भीं तनुमविकलजीवात्मिकामास्थितत्वम् जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विश्वयोने तत्रोद्बुद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन छित्त्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव सत्त्वोन्मेषात् कदाचित् खल्विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः शतमसि रजसि प्रोद्धते दुर्निवारा चित्तं तावद्गुणाश्च ग्रथितमिहमिषस्तानि सर्वाणि रोद्धुम् तुर्ये त्वय्येकभक्तिः शरणमिति भवान् हंसरूपी न्यगादीत् सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च शान्ता बहुविधगतयः कृष्णतेभ्यो भवेयुः त्वं चाचख्याथ सख्येन नु महिततमां श्रेयसां भक्तिमेकाम् त्वद्भक्त्यानन्दतुल्यः खलु खुशयुषां सम्मदक्केन वा स्यात् त्वद्भक्त्या तुष्टबुद्धे सुखमिह चरतो विच्युताशश्च चाशाः सर्वास्यु सौख्यमय्यस्तलिलकुहरगस्येवतो यैकमय्यः सोऽयं खल्विन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्या नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चम् त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मदक्वेन्द्रियाणाम् चित्तार्द्रीभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुध्येत् कथं वा किमु बहुतपसा विद्यया भीतभक्तेः त्वद्गाथा स्वादसिद्धाञ्जन सततमरे मृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु भृताभ्यस्तया तर्ककोट्या ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्र न्यस्ताक्षपूरकाद्यैर्जितपवनपतश्चित्तपद्मं त्ववाञ्चम् ऊर्ध्वाग्रं भावयित्वा रविविदुसुखिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलजरश्यामलं कोमलाङ्गम् आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासश्चन्द्रार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराविरामम् श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेरं चारुस्निग्धोरुमम्बोरुहरैतपरं भावयेऽहं भवन्तम् सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति मुहुर्धारयन्नेशचित्तम् तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम् इत्थं त्वध्यानयोगे सति पुनरनिमार्जष्टसंसिद्धयर्ताः दूरश्रुत्यादयोऽप्यहमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्।